ॐ श्री विनायकाय नमः श्रीसन्तानगणपतिस्तोत्रं नमोस्तु गणनाथाय सिद्धिबुद्धियुताय च सर्वप्रधाय देवाय पुत्रवृद्धिप्रदाय च गुरुधराय गुरवे गोप्त्रे गुह्यासितायते। गोप्याय गोपिताशेष भुवनाय चिदात्मने विश्वमूलाय भव्याय विश्वसृष्टिकराय ते नमो नमस्ते सत्याय सत्यपूर्णाय शुण्डिने एकदन्ताय शुद्धाय सुमुखाय नमो नमः प्रसन्नजनपालाय प्रणतार्तिविनाशिने शरणं भवदेवे सा सन्ततिं सुदृढां कुरु भविष्यन्ति च ये पुत्र मत्कुले गणनायक ते सर्वे तव पूजार्थं निरतास्युर्वरो मतः पुत्रप्रदमिदं स्तोत्रं सर्वसिद्धिप्रदायकं पुत्रप्रदमिदं स्तोत्रं सर्वसिद्धिप्रदायकम् इति श्रीसन्तानगणपतिस्तोत्रं सम्पूर्णम्